ॐ श्रीमात्रे नमः। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वाम् आराध्यां हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयं सम्पंसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् अविकलम्। वहत्येनं सौरिः कथमपि सहस्रेण शिरसा हरः संक्षुद्यैनं भजति भसितो दोलनवीजिम्। अविद्यानाम् अन्तस्तिमिर मिहिरद्वीपनगरी जडानां चैतन्यस्तबक मकरन्द श्रुतिजरी। दरिद्राणां चिन्तामणि गुणनिका जन्मजलदो निमग्नानां दंश्च मुरलिपुवरागस्य भवति। स्वधन्यः पाणिभ्याम् अभयवरदो दैवतगणः। त्वमेका नैवासि प्रकटितवराभीत्यभिनया। भयात्रातुं धातुं फलमपि च वाञ्छासमधिकम्। शरण्ये लोकानां तव हि शरणारेव निपुणो। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुराणानि भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेख्येन वपुषा। मुनीनामप्यन्तः प्रभवति मोहाय महताम्। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः। वसन्तः सामन्तो मलयमरुदायो धनरतः। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा। जगदिदम् अनङ्गो विजयते। क्वणत्काञ्चीदामा करिकलभकुम्भ स्तननता। परिचीणा मध्ये परिणतचरश्चन्द्रवदना। धनुर्बाणां पाशं शृणिमपि दधाना करतलैः। पुरस्तादास्तां पुरमतितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये
सुरवितपिवाटी परिवृते मणिद्वीपे नीपोपवनवती चिन्तामणिगृहे शिवाकारे वञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्द लहरी महीं मूलाधारे कमपि मणिपूरे उतवहं स्थितं स्वादिष्टानि हृदि मरुतमाकाशम् उपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं सहस्रारे पद्मे सहरहसि पत्या विहरसि सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वां भूमिं भुजगनिभम् अद्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुन्दे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुधलकलाश्रत्रिवलय त्रिरेकाभिः सार्धम् तव चरणकोणा परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिससायुज्य पदवी नरं वर्षीयांसं नयनविरसं नर्मसुजडम् अवापाङ्गालोके अतितमनुधावन्ति शतः गलद्वेणीबन्धाः कुचकलसविस्रस्तशिशया हठात् तृप्त्यस्काञ्च्य विगलितदुकूलायुवतयः क्षितौ षट्पञ्चाशत् द्विशमधिकपञ्चाशदुदके हुताशे द्वाषष्टि चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन् मनसि च चतुष्षष्टिरिति मयूखास्तेषाम् अप्युपरि तव पादाम्बुज युगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघटिका पुस्तककरां सकृन्नस्त्वा
सन्निदधते मधुक्षीरद्राक्ष मधुरि मधुरीणा फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणाम् एव भवति विरिञ्चित्रेयस्या तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिला भङ्गरुचिभिर्वशिन्याद्याभिस्त्वा सहजननि सञ्चिन्तयति सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिर्वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणी श्रीशरणिभिर्दिवं सर्वाम्भूर्वीम् अरुणिमणिमग्नां स्मरति यः भवन्त्यस्य स्रस्य वनहरिण शालीननयनाः सहोर्वश्यावश्याः कतिकतिन गीर्वाण गणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य ददतो हरार्दं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्य संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्यासो भ्रमयति रवीन्दु स्तनयुगां किरन्तीमङ्गेभ्यः किरणनिकुरुम्भामृतरसं हृदि त्वामाधत्ते हिमकरशिला मूर्तिद्वयः ससर्पाणां दर्पं समयति सकुन्तादिपैव ज्वरप्लुष्टां दृष्ट्या सुखयति सुदाला तिरया तटिल्लेखार्थं वीं तपनशशिवैश्वानरमयी निषण्णा षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां हृदि कमलमायेन मनसा महान्तः पश्यन्तो भजति परमाह्लादलहरी भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुट नीराजितपदा त्वया वृत्वा
परितृप्तेन मनसा शरीरार्धं अपरमपि शङ्के कृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्याम् आनम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रश्च पयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिव स्तवाज्ञाम् आलम्ब्य क्षणचलितयो भ्रूलतिकयो त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहन मणिपीठस्य निकटे स्थिता ह्येते शश्वन् मुकुलितकरोत्तं समकुटम् विरिञ्ची पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनधो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सखी त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्य क्रमणवचनाद्याहुतिविधि प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्या पर्यायस्तव भवतु यन्ति विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमकाध्यादिविशतः करालं यक्ष्वेलं कबलितवतः कालकलना न सम्भोस्तमूलं तव जननी ताटङ्कमहिमा तव जननी ताटङ्कमहिमा तव जननी ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरस्कैटबबिदः कटोरी कोटीरे स्खलति जहि जम्भारिमकुटम् प्रणम्रेष्वेतेषु प्रसभमुभयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्ते विजयते स्वदेहोद्भूताभिर्गृणिभिरणिमाद्याभिरभिरभिं
शोभितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य तृणयन समृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्दाय भुवनम् स्थितत्तत्तत्सिद्धि प्रसवपरतन्त्रैः पशुपति पुनस्त्वन्निर्बन्धादखिल पुरुषार्थैकघटना स्वतन्त्रं चेतन्त्रं क्षितितलमवातीतरदिगम् शिवशक्तिः कामः क्षितिरतरविशीतकिरणः स्मरोऽहं सः चक्रस्तदनुच पलामारहरयः अमीहृल्लेखाभिः स्थितृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननी नामा वयवथा स्मरं योनिं लक्ष्मीं त्रितयमिदमाधौ तव मनो निदायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुति शतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतशेषः शेषीत्ययम् उभयसाधारणतया स्थितसम्बन्धो समरसपरानन्द परयोः मनस्त्वं व्योमस्त्वं मरुदसि मरुत्सारतिरसि त्वमापस्त्वं भूमिस्त्वयि परिणताया हि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारम् शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरम् परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यं भक्त्या रविशशि शुचीनामविषये निरालोके लोके निवसति भालोक भुवने विशुद्धौ ते शुद्धस्फटिकविशदम् व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिता ययोकान्त्यायान्त्याः शशिकिरणचारूप्यशरणे विदूतान्तर्
मध्वांसा विलसति चकोरीव जगति सम्मीलत् संवित्कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वम् किमपि महतां मानसचरम् यदा नापादष्टादशगुणित विद्या परिणतिर् यदा दत्ते रोषात् गुणमखिलम् अद्यः पयैव तव स्वादिष्टानि कुतवगमदिष्टाय निरतम् समीडे संवर्तम् जननि महतीं तां च समया यदा लोके लोकान् दहति महसि क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारम् रचयति तटित्वं संशक्त्या तिमिरपरिपङ्क्ति स्फुरणया स्फुरन्नानारत्नाभरण परिणद्येन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकचरणम् निषेवे वर्षन्तम् हरमिहिरतप्तम् त्रिभुवनम् तवादारे मूले सहसमयया लास्यपरया नवात्मानमन्ये नवरसमहाताण्डवनट्टम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्याम् जज्ञे जनकजननीमज्जगदिदम् गतैर्माणिक्यत्वम् गगनमणिभिस्सान्द्रघटितम् किरीटम् ते हिमगिरिसुते कीर्तयति यत् सनीडे यश्चाया स्फुरणसबलम् चन्द्रसकलम् धनुः सौनासीनं किमिति न निबध्नाति दिशना धुनोतु ध्वान्तं स्तुलित दलितेन्दीवरवर्णम् घनस्निग्धश्लक्ष्णम् चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमतनवाटी विटपिनां तनोतु क्षेमं नस्तव वदनसौन्दर्यलहरी परिवाह श्रोतः शरणिरिव सीमन्तचरणिः वहन्ति सिन्दूरं प्रबलकभरी भारतिमिर दिशां वृन्दैर्बन्दी कृतमिव नवीनार्क किरणम् हरालय स्वाभाव्याद् अलिकलभशश्रीभिरलकैः हरितं देवत्वं हरिहसति पङ्केरुहरुचिं दरस्मेरे
दशन रुचि किंजल करुचिरे सुगंधो माध्यन्ते स्मरदहन चक्षु मधुविहस ललाटं लावण्यद्युतिविमलम् आभाति समय द्वितीयं तन्मन्ये मकुटघटितं चन्द्रसकलं विपर्यासन्न्यासाद् उभयमपि सम्भूय शमितः सुधालेपस्यूति परिणमति राखासिमकरः भ्रुवौ भुग्ने किं चेत् भुवनभयभङ्ग व्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां ऋतगुणं धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अवसूते सव्यं तव नयनमर्कात्मकतया त्रिया वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलित हेमाम्बुजरुचिः समाधत्ते सन्ध्या दिवसनिचयोरन्तरच्छने विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैक रसिकं कटाक्षव्याक्षेप भ्रमरकलभो कर्णयुगलम् अमुञ्चन्तो दृष्ट्वा तव नवरसास्वाद तरलो अथोया संसर्गाद् अलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गाया गिरिसचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखेषु स्मेराते मयि जननि दृष्टिश्च करुणा गते कर्णाभ्यन्नं गरुतैव पक्ष्माणि ददति पुरां वेदुश्चित्तप्रसमरस विद्रावणफले इमे नेत्रे गोत्रादरपति कुलोत्तं सकलिके तवाकर्णाकृष्ट स्मरसरविलासं कलयतः विभक्तत्रैवल्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रस्य
त्रितयमिदम् ईशानदैते पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्रान् उपरता रजसत्त्वं बिभ्र समैति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीन हृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः नतशो गङ्गा तपनतनयेति ध्रुवमम् त्रयाणां तीर्थानाम् उपनयसि संवेदम् अनघम् निमेषोन्मेषाभ्याम् प्रलयमुदयं याति जगति कवेत्याहो सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाजातम् जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिसुतनिमेषा तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिताः निलीयन्ते तोये नियतमनिमेषा सफरिकाः इयं च श्री बद्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाद्रागीयस्या दरदलितनीलोत्पलरुचा दवीया संदीनम् स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वनेवा हर्म्येवा समकरनिपातो हिमकरः अरालं ते फालीयुगलम् अघराजन्यतनये न केशामादस्ते कुसुमसरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपटमुल्यविलसम् अपाङ्गव्यासङ्गो दिशति सरसन्धान जिषया पुरद्गण्डा भोगप्रतिफलित ताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्यद्रुह्यत्यवनिरतम् अर्केन्दुचरणम् महावीरो मादः प्रमथपतये सज्जितवती सरस्वत्या सूक्ति अमृतलहरी कौशलहरी पिपन्द्या सर्वाणि श्रवणचुल्लुकाभ्याम् अविरलम् चमत्कारश्लाघाचलितशिरसः कुण्डलगला झनकारे सारे प्रतिवचनमाचष्ट युवते
गजपति स्वदीयो नेदीयत फलतु फलमस्माकं वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्तायाः तव सुदतिदन्तच्छदरुचि प्रवक्ष्ये सादृश्यम् जनयतु फलं विद्रुमलसा न बिम्बम् तद्बिम्ब प्रतिफलनराघात् अरुणितम् तुलामभ्यारोढुम् कथमिव न लज्जेत कलया स्मितज्योत्स्नाजालं तव वर्णचन्द्रस्य पिबता चकोरानामासीद् अतिरसतया चञ्चुजहिमा अतस्ते शीतांशोर् अमृतलहरीम् आम्लरुचयः पिबन्ति स्वच्छन्दम् निशि निशिदृशम् काञ्चिकदिया अविश्रान्तम् पत्युर्गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनाया स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्ति परिणमति माणिक्य वपुषा रणेदित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैश्चण्डांश त्रिपुरहर निर्माय विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरसकला विलीयन्ते मातस्तव वदनताम्बूलकमलाः विपञ्च्या गायन्ति विविधमपदानं पशुपते त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैः अपलपिततन्त्री कलरवा निजां वीणां वाणीं विचुलयति शौर्येण निवृत्तम् कराग्रेण स्पृष्टम् तुहिनगिरिणा वत्सलतया गिरिशेनोदत्तम् मुहुरधरपानाकुलतया करग्राह्यं शम्भो मुखमुकुरवृन्तं गिरिसुते कथं खारं भ्रूमस्तव चुबुकमौपं व्यरहितम् भुजाश्लेषां नित्यं पुरदमयि दुःखं टकवती तव ग्रीवाधत्ते मुखकमलनालश्रियमियं श्वतस्वेथा कारागरुबहुल जम्बालमलिना मृणाली लालित्यं वदति यदधो हारलतिका
गलेरेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाह ज्ञानस्य प्रगुणगुणसंख्या प्रतिभुवन विराजन्ते नानाविधमधुररागा करभुवां त्रयाणां ग्रामाणां तिथिनियमसीमान इव मृणाली मृद्वीनां तव भुजलतानां शतशृणां चतुर्भिः सौन्दर्यं सरसिज भवः सौतिवदनैः नकेभ्यः सम्प्रस्यन् प्रथमवदनादन्तकरिपो चतुर्णां शीर्षाणां सममभयहस्तार्पण धिया नकानामुद्योतै नवनयनरागं विहसतां कराणां ते कान्तिं कथय कथयाम कथमु मे कयाचिद्वा साम्यं भजतु कलयान्तकमलं यदि क्रीडल्लक्ष्मी शरणतललाक्षा रसचलं समं देवी स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं न खेदं हरतु सततं प्रस्नुतमुखं यदा लोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भो हेरम्बः परिमृशति हस्तेन जटिते अमूते वक्षोजा अमृतरसमाणिक्यकुतुकौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तो यस्मादविदितवधू सङ्गरसिकौ कुमारावध्यापि विरदवदन क्रौञ्चदलनो वगत्यम्भ स्तम्भेरमदनुजकुम्भ प्रकृतिभिः समारब्धां मुक्तामणिविरमलां हारलतिकां कुचाभोगो बिम्बाधररुचिभिरन्तः सफलितां प्रतापयामीश्रां पुरदमयितो कीर्तिमिवते तव संयं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्यादत्तं द्रविडति सुरस्वाद्यकवय कवीनां प्रौढानाम् अजनिकमनीयकवयिता हरक्रोधज्वालावलिभिः कवलीडेन वपुषा गभीरे चेनाभिसरति कृतसङ्गो मनसि जः समुत्तत्सौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननी रोग
रोमावलिरीति यदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृशे मध्ये किंचित् जननि तव यद्भाति सुधिया विमर्दादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योम प्रविशदिव नाभिं कुहरिणी स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलसा कलावालं कुन्दं कुसुमशरतेजो हुतभुजः रतिर्वीणाघारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धे गिरिसनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमूर्ते नारीतिलक छनकैः स्तुत्यतैव चिरं ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्थास्ते न भवतु कुशलं शैलतनये कुचौ सद्यः सिद्ध्यस्तटघटितकूर्पाशविदुरौ कषसो मूले कनककलशाभौ कलयथा तव स्त्रातुं भङ्गादलमिति वलग्नं तनुभुवा त्रिधानद्धं देवी त्रिवली लवली वल्लिभेरेव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजा नितम्बादाच्छिद्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बप्राद्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदली काण्ठपटलीम् उभाभ्याम् ऊरुभ्याम् उपनयति निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्याम् गिरिसुते विधिज्ञे जानुभ्याम् विभुतकरिकुम्भ द्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भो गिरिसुते निषङ्गो जङ्गेते विषमविशिको वाढमकृत यतप्रिये दृश्यन्ते दशशरफला पादयुगली नखाग्रच्छद्मानः सुरमकुटचाणैकनिशिताः श्रुतीनां मूर्धानो ददति तयो शेखरतया ममाप्येतो मातः शिरसि दयया देहि चरणं ययोपाद्यं पातः पशुपति
जटाजूटतटिनी ययोर्लाक्षा लक्ष्मी अरुणधरी चूडामणिरुची नमो वाक्कं भ्रूमो नयनरमणीयाय पदयो तवास्मै द्वन्द्वाय पुटरुचिरकालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनाम् ईशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमतवैलक्ष्यनमितं ललाटे वत्तारम् चरणकमले ताडयति ते चिरादन्तशल्यं दहनघृतमुन्मूलितवता तुलाकोटिक्वाणी किलिकिलितम् ईशान रिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुर निशायां निद्राणं निशिचरमभागे च विशद वरं लक्ष्मीपात्रं श्रूयमति सृजन्तौ समयिना सरोजं त्वत्पादो जननि जयतश्चित्रमिह किं पदं ते कीर्तीनां सपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमटी कर्परतुलां कथं वा बाहुव्याम् उभयमनकाले पुरभिदा यदादायं यस्तं दृशदि दयमानेन मनसा न कैर्नाकस्त्रीणा करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसतैव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किशलयकराग्रेण ददता दरिद्रेभ्यो भद्रा श्रियमणिसमस्नाय ददतौ दधाने दीनेभ्यः श्रियमणिसमासानुसदृशीम् अमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्म्य मन्दारस्तबकसुभगे यातु चरणे निमज्जं मज्जीवः करणचरणत षट्चरणता पदन्यासक्रीडा परिचयमिवारब्धुमनसः कलं तस्येकेनं भवनकलहंसानगरति अतस्तेषां शिक्षां शुभगमणिमञ्जीररणिथ चलादाच्छक्षाणम् चरणकमलम् चारुचरिते
गतास्ते मञ्चस्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छाया घटितकपटः प्रच्छदपटः स्वदीयानां भासां प्रतिपन्नरागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अरालाकेतेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभा कुचकटे वृषं तन्वी मध्ये ऋतुरुरतिजारोगविषये जगत्त्रातुं शम्भो जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् हतस्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादा सरलकरणानाम् असुलभा तथाह्येते नीताः शतमकमुखा सिद्धिमतुला तव द्वारोपान्तस्थितिभिर्हणिमाध्याभिरमराः कलङ्त्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सतीनामचरमे कुचाभ्याम् आसङ्गः पुरवकसरो अप्यसुलभः गिरामाहुर्देवी द्रुहिणगृहिणीमागमविधो हरे पत्नी पद्मा हरतटचरीमद्रितनया तुरीया कापि त्वं दुरधिगमनिसीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालस्तकरसं पिबेयं विद्यार्थी तव चरणे जनजल प्रकृत्या मूकानामपि च कविता कारणतया कदा धस्ते वाणी मुखकमल ताम्बूलरसता सरस्वत्या लक्ष्म्या विधिहरितपद्मा विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपितपशुपालनया
प्रीतिकर परानन्दाभिक्यं रचयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासोऽस्ये चन्द्रोत्पलजललवैः अर्घ्यरचना स्वकीयैरम्बोभिः सलिलनिधिसौरित्यकरणम् त्वदीयाभिर्वाभिस्तव जननी वाचा स्तुतिजिनम् निधे नित्यस्मेरे निरवधि गुणे नीति निपुणे निरागाढज्ञाने नियमपरचित्तैकनिलये नियत्या निर्मुक्ते निखिलनिगमान्तस्तुतपथे निराडङ्गे नित्ये निगमय ममापि स्तुतिमिमाम् इति श्री शंकराचार्य विरचिता सौन्दर्यलहरी समाप्ता।